ॐ श्रौत्रार्हन्ति चणैर्मुण्णैर्महर्षिभिरहर्दिवन्तोऽष्टुयमानोऽप्युग्नो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे 30 पाठः गतपाठः प्रवृत्तः। अस्मिन् 30 पाठे सर्वादौ वस्वेकायाद्घसान् इति सूत्रं वयं पठितवन्तः। अस्य सूत्रस्य तत्र अर्थः दृष्टः यत् कृतद्विर्वचनानाम् एकाचाम् आदन्तानां घसेश्च वसोरिट्। अत्र वसुः नाम वसोः इट् नाम प्रकृते क्वसुः इति लिटः स्थाने यः विहितः तद्विषये इदमुक्तम्। अतः क्वसुश्च इति सूत्रसम्बद्धानि इमानि उदाहरणानि अत्र अस्माभिः चर्चितानि। ततः नान्येषाम् इति नियमार्थमिदं सूत्रं कृतम्। एकाचः उदाहरणं द्वयं दृष्टम्। आदिवान् आरिवान्, आदन्तस्य ददिवान्, घस् इत्येतस्य जक्षिवान्, दलकृत्यं तु बभूवान् इति पठितम्। ततः भाषायां सदवसश्रुवः इति सूत्रं पठितं। सदादिभ्यः भूतसामान्ये भाषायां लिड्वा स्यात्, तस्य च नित्यं क्वसुः इति पठितं। निषेदुषीम् आसनबन्धधीरः इत्यत्र निषेदुषीम् इति उदाहरणं दृष्टं। ततः अध्यूषुषः इति षष्ठ्यन्तः प्रयोगः अयमपि साधितः। अध्यूषुषः ताम् अभवज्जनस्य, श्रुधातोः तु शुश्रुवान् इति उदाहरणं पठितम्। ततः अग्रिमं सूत्रं पठितं। तेन केचन शब्दाः निपातिताः। उपेयिवाननाश्वाननूचानश्च इति एते निपात्यन्ते इत्युक्तम्। उपपूर्वात् इणः भाषायामपि भूतमात्रे लिड्वा तस्य नित्यं क्वसुः इट् उपेयिवान्। उपेयुषः स्वामपि मूर्तिम् अग्र्याम् इत्यत्र उपेयुषः इति षष्ठ्यन्तं दृष्टम्। उपेयुषी इति स्त्रियां रूपं दृष्टम्। अपि च तत्र उक्तम् उप इति अविवक्षितं वर्तते। तेन उपसर्गराहित्ये अपि च उपसर्गान्तरे सत्यपि रूपाणि भवन्ति। ईयवान्, ईयीवान्, समीयीवान् इत्यादीनि। ततः नैपूर्वाद् अश्नातेः क्वसुः इडभावश्च भवति इति तत्र उक्तम्। ततः तत्र अनाशुषः इति रूपम् उदाहृतं। तत्र भारवीप्रयोगः दर्शितः। घृतजयधृतेरनाशुषः इति भारविः। अनूचानः इति प्रयोगविषयोक्तम्। अनुपूर्वाद् वचेः कर्तरिकान च, वेदस्य अनुवचनं कृतवान् अनूचानः इति तत्र उक्तम्। ततः विभाषा गमहनविदपिषाम् इति इड्विकल्पविधायकं सूत्रं पठितम्। एभ्यः वसोः इड्वा इति। जग्मिवान्, जग्नवान्, जघ्निवान्, जघन्वान्, विविदिवान्, विविद्वान्, विविशिवान्, विविश्वान्। ततः उक्तं विशिना साहचर्यात् विन्दतेर्ग्रहणं, वेत्तेस्तु विविद्वान् इति। ततः नेड्वशीकृति इति इणनिषेधः भवति, नाम क्व विविद्वान् इत्यत्र। ततः दृशेश्च इति वार्तिकं पठितम्। अनेनापि वसौ परतः तत्र दृशधातोः वसौ परतः वसः इडागमविकल्पः उक्तः। ददृशिवान्, ददृश्वान्
इति उदाहरणं तत्र दृष्टम्। ततः अग्रे शतृशान च प्रत्ययविधायकं सूत्रम् अस्माभिः पठ्यमानं च अस्ति। लटः शतृशान चावत् प्रथमा समानाधिकरणे इति सूत्रस्य अर्थः दृष्टः। प्रथमान्तेन समानाधिकरण्ये सति इत्यर्थः। नाम लटः स्थाने शतृशानचौ इति भवतः यदा लकारस्य अप्रथमान्तेन समानाधिकरण्यं भवति तथा एव इति। समानाधिकरण्यं लकारस्य प्रथमान्तेन सह अपि भवति, परन्तु अप्रथमान्तेन अपि यदा भवति तदा एव, अप्रथमान्तेन यदा भवति तदैव लटः स्थाने शत्रुप्रत्ययः शानच् प्रत्ययश्च भवति इति। तत्र उदाहृतं पचन्तं चैत्रं पश्य इति। अस्मिन् उदाहरणे एव चर्चा अस्माभिः क्रियमाणा अस्ति, इतोपि कर्तव्यः वर्तते। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। अश्नातेरिति अशभोजने श्नाविकरणः क्रियादिः लिटः क्वसुः द्वित्वम् अत आदेः इति दीर्घः सवर्णदीर्घः द्विहल्त्वाभावान् ननुटु अश्नोतेश्च इत्यपि ननुटु श्नुविकरणस्थस्यैव तत्र ग्रहणात् नय उपपदसमासः न लोपो नयः तस्मान्नुडचि इति भावः वचेः कर्तरीति न तु भावकर्मणोरिति भावः कानचि यजादित्वात् सम्प्रसारणं पूर्वरूपं सवर्णदीर्घः विभाषागमः न इत्यादि स्पष्टं लटः शतृशानचौ वर्तमाने लट् इति पूर्वसूत्रविहितस्यैव एतौ शतृशानचौ अनन्तरस्येति न्यायात् वर्तमानसामीप्ये इत्यादि भाष्ये स्पष्टं शत्रुप्रत्यये शकारऋकाराविधौ पचन्तमिति पाकानुकूलव्यापाश्रयम् इत्यर्थः इति एतावत्पर्यन्तः व्याख्याभागः अस्माभिः पठितः। इदानीं पचन्तं चैत्रं पश्य इति उदाहरणम् अस्माभिः साधितं खलु। पचन्तम् इति शत्रन्तं साधितं खलु। तत्र चैत्रम् इति पदं यद्दृश्यते तद्वितीयान्तं वर्तते, नाम अप्रथमान्तं वर्तते। सम्यक्। चैत्रम् इति पदं यमर्थं कथयति, एवं खलु। तत्र पचधातोः वर्तमाने विहितः यः लट् सः लट् अपि तमेव अर्थं कथयति, एवं खलु। यतः चैत्रः तत्र पाकक्रियायां कर्ता वर्तते। सम्यक्। पचन्तं पचधातोः आदौ लट् खलु विहितः। लट् कस्मिन् तत्र विहितः वर्तते? कर्तृर्थे एव विहितः वर्तते, एवं खलु। परन्तु प्रकृते दर्शनक्रियायां तु चैत्रः कर्मभूतः अप्रथमान्तः। अतः प्रकृते अप्रथमान्तेन लटः समानाधिकरण्यं वर्तते, एवं खलु। समानाधिकरण्यं नाम समानवृत्तित्वं, समानः अर्थः तत्र वर्तते उभयोः, एवं खलु। समानार्थवृत्तित्वम् इति अत्र विवेकः कर्तव्यः। अस्तु, व्याख्याता कथयति अग्रे। आदौ उक्तवान् पाकानुकूलव्यापाराश्रयमित्यर्थः। आम्, अपि च इदमपि अत्र स्मर्तव्यम्। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं 30 पाठः अस्मत्क्रमे प्रवृत्तः। अधुना तावत् अस्माकं क्रमे पूर्वकृदन्तप्रकरणस्य 31 पाठः आरब्धः भवति।
तत्र तदेव व्याख्यातारं पश्यामः। पाकानुकूलव्यापाराश्रयं पश्य कं चैत्रम् इति पचन्तं, तत्र कीदृशं पचन्तं चैत्रम् इति भावः। कथयति, कथमयम् अर्थः लभ्यते इति चेत् क्रियाप्रधानमाख्यातं सत्त्वप्रधानानि नामानि इति सिद्धान्तात् निरुक्तग्रन्थसिद्धान्तः उच्यमानः अस्ति एषः। आख्यातं यद्भवति तत् क्रियाप्रधानं भवति, एवं खलु। नाम तत्र व्यापारस्य, क्रियायाः नाम व्यापारस्य प्राधान्यं भवति। सत्त्वप्रधानानि नामानि, नामानि यानि भवन्ति तानि तु सत्त्वप्रधानानि भवन्ति। सत्त्वञ्च नाम किम् इति चादयो सत्त्वे इत्यादिषु सूत्रेषु तत्र अस्माभिः चर्चितम्। विभक्तिलिङ्गसङ्ख्याकारकवचनादीनि तत्र अन्तर्भवन्ति किल। तर्हि प्रकृते अपि तत्र वस्तुतः व्यापारः नाम क्रियाविशेषः यः अस्ति तादृशव्यापारविशेष्यकशाब्दबोधः मुख्यतया अत्र ज्ञातः भवति। पाकानुकूलव्यापाराश्रयः वस्तुतः तद्व्यापारस्यापि यः आश्रयः वर्तते कः, चैत्रः, सः कीदृशः वर्तते, पचन् नाम पाकक्रियां कुर्वन् अस्ति, तं पचन्तं चैत्रं पश्य इति अत्र समन्वयनं कर्तुं यत्नः विधेयः। अस्तु, अग्रे पश्यामः। शतुः शित्वेन सार्वधातुकत्वात् शपि, एवं खलु। पच् अत्, पच् अत्, अतो गुणे पच् पच् अत् इति पररूपं। ततः नुम् इत्यादिकं तु उक्तमेव, नाम तत्र भवत्येव उगितजां सर्वनामस्थाने अधातोः इत्यनेन। अतः तत्र पचन्तम् इति सिद्ध्यति द्वितीया विभक्तेः एकवचने। अग्रे शानचः विषये उच्यते। शानची शचावितौ। तर्हि किम् अवशिष्यते? आन इत्येव अवशिष्यते, एवं खलु। अग्रे कथ्यते आने मुकु, नाम अत्र पच आन इत्यवस्थायां मुगागमः, यदा लक्ष्यम् अस्ति पचमानं चैत्रं पश्य, अतः मुगागमविधायकं सूत्रमत्र उच्यते आने मुकु इति। तत्र आने इति सप्तम्यन्तं भवति, सप्तमी विभक्तेः एकवचनान्तं भवति। मुकु इति तु प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। तत्र व्याख्याता कथयति अङ्गस्य इत्यधिकृतम् अतो येयः इति पूर्वसूत्रात् अनुवृत्तेन षष्ठ्या विपरिणतेन अता विशेष्यते किम् अङ्गम्, खलु। नाम तत्र अतो येयः इत्यत्र अतः इत्यत्र भिन्ना विभक्तिः, अत्र षष्ठ्यन्ततया विपरिणम्यते। अतो येयः इति च सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। कथयति तदन्तविधिः तदाह तदन्तस्येति, क्षन्तव्य अदन्तस्येति, मूले पश्यन्तु। अदन्तस्य अङ्गस्य मुमागमः स्यात् आने परे, समीचीनं। तर्हि अदन्तमङ्गं कथं सम्पद्येत अत्र इति चेत् शपा सम्पद्यते। अतः
पचा आना ततः मुखागमः कस्य अदन्तस्य अङ्गस्य स च कित्वात् अन्तावयवः व्याख्याता कथयति मुखः ककारः इकारः उच्चारणार्थः कित्वात् अन्तावयवः अतः पचम आन पचमान द्वितीया विभक्तेः एकवचने पचमानं चैत्रं पश्य डुपचष् इति च स्वरितेत्वात् उभयपदित्वं भजते धातुः एवं खलु यतः आत्मनेपदिभ्यः एव शानच् भवति खलु तङ् तङ् अपि च आनुन् आन एवं खलु अनयोः आत्मनेपदसंज्ञा वर्तते तर्हि आत्मनेपदप्रत्ययविधानं कस्मात् इति चेत् अनुदात्तङ्गित आत्मनेपदम् अथवा स्वरितञ्यतः कर्तृव्यवहारे इति चेत् अयं पच् यः धातुः सः अनुदात्तेत् अथवा स्वरितेत् यदि भवति तदा अस्मात् तत्र आत्मनेपदप्रत्ययः भवति अत एव अयं धातुः तत्र उभयपदी भवति उभयपदित्वम् अस्य भवति प्रायः अनुदात्तेत् अस्ति इति चिन्तयामि अनुदात्तेत् सुपठितः धातुपाठः द्रष्टव्यः अस्तु आम् अग्रे उच्यते व्याख्याता कथयति अनुवर्तमाने इति मूले लडित्यनुवर्तमाने पुनर्लड्ग्रहणम् अधिकविधानार्थं व्याख्याता कथयति वर्तमाने लट् इति पूर्वसूत्रात् अनुवृत्तस्य लडित्यस्य षष्ठ्या विपरिमाणेन विपरिणामेन इति वक्तव्यम् अस्ति व्याख्यायां विपरिमाणेन इति जातमस्ति अतः तत्र विपरिणामेन इति शुद्धं कृत्वा लेखनीयं यदि भवतां पुस्तके शुद्धमस्ति तर्हि क्लेशो नास्ति अस्तु यतः विभक्तिविपरिणामविषयः खलु उच्यमानः अस्ति तर्हि उक्तार्थलाभे सति इत्यर्थः अधिकेति मूले उक्तं खलु अधिकविधानार्थं कथयति सूत्राक्षरानारूढस्यापि अर्थस्य लाभार्थमित्यर्थः नाम सूत्राक्षरैः यावान् अर्थः ज्ञायमानः अत्र वर्तते ततोपि अधिकस्य कस्यचित् अपेक्षितस्य अर्थस्य लाभार्थम् अत्र पुनः लड्ग्रहणं कृतं वर्तते इति भावः कथयति तेन प्रथमासामानाधिकरण्येऽपि क्वचित् नाम अप्रथमासामानाधिकरण्यमित्युक्तं खलु अतः प्रथमासामानाधिकरण्येऽपि क्वचित् भवति सर्वत्र न क्वचित् भवति इति उच्यते वस्तुतः प्रायशः व्यवह्रियते एव प्रथमासामानाधिकरण्यत्वेन एव वस्तुतः आधिक्येन व्यवह्रियते तर्हि उदाह्रियते सन् ब्राह्मणः कथयति असभुवि शत्रुवृत्तयः शपो लुक् श्नसोरल्लोपः इत्यनेन अकारस्यापि लुक् भवति सन् ब्राह्मणः इति उच्यते एवं पचन् देवदत्तः पठन् देवदत्तः इत्यादयः अपि प्रयोगम् अनुसृत्य तत्र व्यवहर्तुं शक्याः ततः वार्तिकमत्र वर्तते व्याख्याता इङ्गितं करोति माङीति मूले पश्यामश्चेत् माङ्याक्रोशे इति वाच्यं माङीति सप्तम्यन्तम् आक्रोशे इति सप्तम्यन्तं वाच्यमिति प्रथमान्तम् तत्र उच्यते माङि प्रयुज्यमाने न वार्तिकस्य अर्थं कथयन्नस्ति व्याख्यातं माङि प्रयुज्यमाने आक्रोशे गम्ये माङः प्रयोगः अपेक्षितः आक्रोशश्च तत्र गम्यमानः स्यात् लटः सदृशानचौ इति वक्तव्यमित्यर्थः सम्यक्
अग्रे उदाह्रियते। मा जीवन्निति मा जीवन् यः परावज्ञा दुःखदग्धोऽपि जीवति। एवं खलु। अर्थः कः? व्याख्यातारं पश्यन्तु। न जीवति अयम् अनुपकारित्वादिति मृतप्रायः इत्यर्थः। मूले पश्यन्तु। मा जीवन् यः परावज्ञा दुःखदग्धोऽपि जीवति, नाम यः परेषाम् अवज्ञया प्राप्तं यद्दुःखं तेन दुःखेन दग्धः सन् अपि जीवति, सः मा जीवन् इति। सः तु जीवनमेव न कुर्यात् इति। सः तु मृतपर्यायः, नाम प्रकृते आक्रोशविवक्षा वर्तते। एवं खलु। अर्थः लटः एव, परन्तु आक्रोशः अत्र गम्यमानः अस्ति। एवं खलु। कथयति माङ्गिलुङ् इति प्राप्ते एतद्वचनसामर्थ्यात् लट् न सर्वलकारापवादः माङ्गिलुङ् इति अस्ति खलु। तत्प्राप्ते तत्र आक्रोशे गम्यमाने अयं लट् अत्र प्राप्तः भवति। वस्तुतः अयं लट् तत्र आक्रोशे गम्यमाने सर्वलकारापवादः वक्तुं शक्यः माङ्ये उपपदे सति। वस्तुतः लटः शतृशानचौ अत्र। एवं खलु। अत एव नाम एतद्विधानसामर्थ्यादेव प्रकृते सर्वलकारापवादं लुङं प्रबाध्य लटः प्रवृत्तिः भवति। अतः लटः स्थाने एव खलु शतृशानचौ इति भावः। सम्यक्। अग्रे व्याख्याता अत्र कथयन्नस्ति किं मा पचमान इत्यप्युदाहार्यं नाम शानचः पक्षे। अस्तु अग्रे लटशतृशानचौ इत्येव सिद्धे किमर्थम् इदमित्यदाह, नाम इदं वार्तिकं कुतः? कथयति माङिलुङ् इति तदस्माभिः पठितमेव खलु। माङिलुङ् इति प्राप्ते एतद्वचनसामर्थ्यात् लट् इति। सम्यक्। इति एतावान् विशेषः शतृशानचावप्रथमासमानाधिकरणे इति सूत्रे भवति। अधुना अग्रिमं सूत्रं पठामः। सूत्रं मूले व्याख्यायां च भवति सम्बोधने च इति। यद्यपि अस्माभिः प्रकरणान्तरे एतादृशमेव सूत्रं पठितं, परन्तु तत्र प्रकरणानुरोधेन अनुवृत्तिभेदेन च सम्बोधने प्रथमा विभक्तिः भवति इति अर्थः। प्रकृते तु भिन्नः अर्थः। सम्बोधने इति सप्तम्यन्तं भवति, च इति तु अव्ययपदं भवति। व्याख्याता कथयति लटशतृशानचाविति शेषः लटशतृशानचावप्रथमासमानाधिकरणे। वस्तुतः लटशतृशानचौ इत्येतस्यैव अत्र अनुवर्तनं। प्रथमासमानाधिकरणार्थः अयम् आरम्भः। एवं खलु। यतः सम्बोधनमपि काचित् प्रथमा एव अस्ति खलु। सम्बोधने च इत्यनेन विधीयते वा न वा? कथयति पूर्वसूत्रस्थ। अस्तु आदौ उदाहरणं पश्यामः अत्र। हे पचन्, हे पचमान, हे पचन् इत्यादिषु वयं पश्यामः सम्बुद्धेः लोपः भवति। हे पचमान इत्यत्रापि लोपः भवति। अग्रे कथयति व्याख्याता पूर्वसूत्रस्थपुनर्लट्ग्रहणस्य अधिकविधानार्थत्वादेव सिद्धे प्रपञ्चार्थमिदम्। एवं खलु। अस्तु इति
सम्बोधने च इति सूत्रगतविशेषः पचन् पचमानः इत्यत्र प्रक्रिया पूर्वदेव अस्ति। विशेषः पचन् पचमानः नाम विभक्तिः न श्रूयते, लोपः भवति तावदेव। इदानीं साक्षात् अव्यवहितम् अग्रिमं सूत्रं पठनः। तत्र अग्रे सूत्रमुच्यमानं वर्तते। मूले व्याख्यायां तु लक्षणहेत्वोः इत्युक्तं। मूलं पश्यामश्चेत् लक्षणहेतोः क्रियायाः इति दृश्यते सूत्रं। तत्र शतृशानच प्रत्ययविधायकमेव इदं सूत्रं। लक्षणहेत्वोः इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः द्विवचनान्तं। क्रियायाः इति तु षष्ठ्यन्तं भवति। लक्षणञ्च हेतुश्च, लक्षणहेतु तयोः लक्षणहेत्वोः इत्येवं विग्रहः इतरेतरयोगद्वन्द्वतया अत्र कार्यः। ततः व्याख्याता कथयति, लक्ष्यते ज्ञाप्यते अनेन इति लक्षणं ज्ञापकं। प्राक्तनप्रकरणेषु अपि पर्याप्ततया एषा व्युत्पत्तिः अस्माभिः श्रुता। सम्यक्। तदाह क्रियायाः परिचायके इति प्रकृते लटश्चतृशानचापप्रथमासमानाधिकरण इत्यतः लटश्चतृशानचौ इति अनुवर्तेते पदे धातोः इति अधिकारस्तु अस्ति एव। सूत्रार्थः द्रष्टव्यः। क्रियायाः परिचायके हेतौ, लक्षणहेतोः क्रियायाः, क्रियायाः परिचायके इति एकः विषयः। हेतौ च अर्थे वर्तमानात् धातोः लटः शतृशानचौ स्तः। सम्यक्। एतादृशः द्विविधः धातुः अत्र अपेक्षितः। व्याख्याता कथयति, धात्वर्थस्य लक्षणत्वे हेतुत्वे च द्योत्ये इति यावत्, नाम मूलार्थः तथैव भवति धातोः, परन्तु तत्र लक्षणत्वम् अथवा हेतुत्वं द्योत्यं भवेत्। द्योत्ये इति यावत्। अग्रे कथयति, कर्तैव प्रत्ययार्थः, प्रत्ययस्य अर्थस्तु कर्ता एव, कर्तरि एव विधीयते इति भावः। यतः शत्रुप्रत्ययः शानच् प्रत्ययः अयं कृतप्रत्ययः खलु, कृतप्रत्ययः कर्तरि विधीयते। अस्तु, अग्रे कथयति, तत्र उदाह्रियते, शयाना भुञ्जते यवना इति एवं खलु। तथा एवं रीत्या ये खादनं कुर्वन्ति ते यवनाः इति उदाहरणेन ज्ञायमानं वर्तते। एवं खलु। शयाना भुञ्जते यवनाः। व्याख्याते, अत्र भोजनकालीनं शयनं भोक्तुः यवनत्वसूचकं नाम ज्ञापकम्। एवं खलु। इति तु लक्षणे उदाहृतं, हेतौ उदाहरति। तदेव कथयति व्याख्याता अपि, हेता उदाहरति। किम् अर्जयन् वसति इति मूले पश्यन्तु। अजयन् इति जातमस्ति, परन्तु तत्र रेफं स्थापयन्ति चेत् निर्भ्रमः भवेत् विषयः। अर्जयन् वसति कथयति, अर्जनाय वसति इत्यर्थः। सम्यक्। अर्जप्रतियत्ने चौरादिकः स्वार्थनिजन्तात् शत्रुप्रत्ययः शप् अर्जि अत् धातोः गुणः अयादेशः अर्जयत्। विभक्तिकार्ये कृते नुमादिकं च नुमादिके च कृते अर्जयन् वसति। एवं खलु।
अर्जनाय वसति इत्यर्थः। अत्र वासे हेतुः अर्जनम् अस्ति इति भावः। सम्यक्। ततः हेतावुदाहरणान्तरमाह इति कथयति। हरिं पश्यन् मुच्यते। पश्यन् इति शत्रन्तं लक्षणहेतोः क्रियायाः इत्युच्यमानम् अस्ति। अत्र नाम हेतुत्वं गम्यमानम् अस्ति। कथयति हरिदर्शनेन संसारदुःखान् मुच्यते इत्यर्थः। मोचने अत्र हरिदर्शनं कारणम्, एवं खलु। तदेव मूले उक्तं हेतुः फलं कारणं च। हेतुः नाम फलं कारणं वा अत्र ग्राह्यं लक्षणहेतोः इत्यत्र। सम्यक्। तत् अत्र व्याख्यातपूर्वपक्षम् उत्थापयति। ननु धनाद्यर्जनस्य वाससाध्यतया कथं तस्य वासहेतुत्वम्, एवं खलु। आह इत्यतः आह हेतुः फलं कारणं च। इष्टसाधनता ज्ञानस्य वासप्रवृत्तौ हेतुतया इष्टस्य अर्जनस्यापि वासहेतुत्वम् इति भावः, एवं खलु। इति उदाहरणगतः विशेषः अग्रे उच्यते। कृत्यचः नाम पूर्वम् अणत्वं स्मारयन्नस्ति। प्रपीयमाण इति प्रपीयमाणः सोमः कथयति। अत्र भिन्नपदस्थत्वात् कथन्नत्वम् इत्यतः आह कृत्यच इति, एवं खलु। तत्र पापानेति धातुः भवति। प्रौसर्वपूर्वात् पाधातोः णिच् प्रत्ययः, एवं खलु। तत्र पादं न्याङ्यमाङ्यसपरिमहरुचिनिर्तिवदवसः इत्यनेन आत्मनेपदित्वं भवति। अतः लटः स्थाने लक्षणहेतोः क्रियायाः इत्यनेन सूत्रेण शानजादेशः भवति। तत्र युगागमः अपि भविष्यति खलु धातोः। शाच्छासाः वाव्यावेपां युक् प्रपा य इ आन णिनिटि इत्यनेन इकारस्य लोपः। ततः गुमास्तकापाजाहतिसामहलि इत्यनेन ईत्वं प्रपीय शप् अपि आगच्छति खलु। प्रपीय आ मान प्रपीयमान। तत्र कथयन्नस्ति अयं किं नाम भिन्नपदस्थत्वात् कथन्नत्वम् इत्यतः कृत्यचः, एवं खलु। कृति अजः परतः विद्यमानः यः नकारः तस्य पूर्वपदस्थान्वितात् परतः विद्यमानस्य णत्वं भवति इति पूर्वम् अस्माभिः सुष्ठु पठितमेव कृत्यप्रकरणे। अतः प्रपीयमाणा विभक्तिकार्ये कृते प्रपीयमाणः सोमः इति प्रयोगः अत्र सिद्धो भवति, एवं खलु। इति अत्रत्यः कश्चन विशेषो भवति। इदानीम् अग्रे पश्यामः। अग्रे ईत्वविधानं साप्तमिकम् उच्यमानं वर्तते। तत्र सूत्रं भवति मूले व्याख्यायां च। ईदासः इति सप्तमाध्यायस्य द्वितीयः पादः। तत्र इदमुच्यते। सूत्रे प्रथमं पदं वर्तते ईत् इति प्रथमान्तमेव, प्रथमाविभक्तेः एकवचनान्तम्। आसः इति पञ्चम्यन्तं, पञ्चमीविभक्तेः एकवचनान्तम्। ततः तदेव व्याख्याता अपि कथयन्नस्ति। आसः इति पञ्चमी।
प्रकृते आनेमुक् इत्यतः आने इति अनुवर्तते। तदेव कथयन्नस्ति आनेमुक् इत्यतस्तदनुवर्तेरिति भावः। आनस्येति सूत्रार्थः उक्तः खलु किम् तत्र आसः परस्य आनस्य ईत् स्यात्। सम्यक्। तर्हि आस उपवेशने इति धातोः शानच् प्रत्ययः एव शत्रुन। एवं खलु तङानामात्मनेपदे तङानामात्मनेपदम् इत्युक्तत्वात् आसधातुः आत्मनेपदी। अतः आस् आन प्रकृतसूत्रेण किमुक्तम् आसः परस्य आनस्य ईत् स्यात्। तर्हि तत्रापि आदेः परस्य तदेव पश्यन्तु अग्रे कथयन्नस्ति आदेः परस्य नाम परस्य यदुक्तं तस्य आदेः बोध्यम्। आन इत्यत्र यः आकारः तस्य स्थाने एव ईत् इति आदेशः। अतः आस ईन आसीन कर्तृ शानच्। अतः विभक्तिकार्ये कृते आसीनः इति प्रयोगः सिद्धः भवति। सम्यक्। शब्दाधिकारे साधितः विद्वान् इति शब्दः तत्र वसुरिति आदेशः यः उक्तः तत् अधुना अत्र उच्यमानः वर्तते, अस्माभिः पठ्यमानः अस्ति। 36 सूत्रं भवति सप्तमाध्यायस्य प्रथमपादस्य अग्रिमं। मूले व्याख्यायां च दृश्यते विदेश्चतुर्वसुः इति। तत्र विदेः इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति। शतुः षष्ठी विभक्तेः एकवचनान्तं भवति। वसुः इति प्रथमान्तं भवति इत्यस्ति। तत्र प्रकृतसूत्रस्य अर्थः ज्ञेयः यदि तर्हि किं किम् अनुवर्तते इति द्रष्टव्यम्। वेत्तेरिति अत्र तुह्योस्तादङ्गाशिष्यन्यतरस्याम् इत्यतः अन्यतरस्याम् इति अनुवर्तते। कथयति वेत्तेरिति विदज्ञाने इति लुगुविकरणस्यैव ग्रहणं शतुः परस्मैपदत्वात् विद्यतेर्विन्तेश्च आत्मनेपदित्वात् यद्यपि विन्दतिः उभयपदी तथापि तस्य न ग्रहणं निरनुबन्धकग्रहणे न सानुबन्धकस्य इत्युक्तेः इति भावः। एषा परिभाषा बहुत्र श्रुता विचारिता च अस्ति अस्माभिः। वा स्यादिति तुह्योस्तादङ् इत्यतस्तदनुवृत्तेरिति भावः इति। मूले उक्तं खलु वेत्तेः परस्य शतुः वसुरादेशः वा स्यात् इति। विदधातुः भवति, तस्मात् लटशतृशानजावप्रथमासमानाधिकरण इत्यनेन शत्रुप्रत्ययः भवति। विद् अत् अस्य शतुः अपि स्थाने विदेः शत्रुवसुः इत्यनेन वसु इति आदेशः भवति। तत्र उकारः इतसंज्ञकत्वात् गच्छति, वस् इत्येव अवशिष्यते। एवं खलु उगित् अस्ति अयम् आदेशः। तर्हि विद्वस् इति भवति। विद्वस् इति शब्दः सिद्धः भवति, सुप्रत्ययः नुम् भवति, उगिजां सर्वनामस्थाने धातोः विद्वनस्। ततश्च प्रकृते दीर्घः भवति, अत्वसन्तस्य च धातुः असन्तत्वमस्ति खलु। विद्वान्स् सुलोपः भवति, ततः विद्वान् इति लभ्यते। विद्वान् विद्वांसौ विद्वांसः, विद्वांसं विद्वांसौ विदुषः,
एवं खलु इत्यादीनि सर्वाणि अपि रूपाणि अस्माभिः शब्दाधिकारप्रकरणे हलन्तशब्दानां पठनसमये पुल्लिङ्गे विस्तरेण साधितानि सन्ति। अग्रे कथयति विदुषीति कथयति उगित्वान्नीप् अपि च वसोः सम्प्रसारणम् इत्यनेन सम्प्रसारणं भवति। वा न वा? पूर्वरूपं षत्वं नीपि सति निमित्तं सम्प्रसारणाय लभ्यते। अतः यथा विदुषः इत्यादिषु सम्प्रसारणं भवति तद्वत् प्रकृतेपि वसोः सम्प्रसारणम् इत्यनेन वकारस्य स्थाने सम्प्रसारणं भवति इति भावः। अतः विदुषी मूले विद्वान् एतदनन्तरं विदन् इति दृश्यते, तत्तु न युज्यते। विदन् इत्येव इति तु सम्बोधनं विद्वन् इति भवेत् खलु। ओ क्षन्तव्यः, सम्यगस्ति तद्रूपं। नाम पक्षे एते परस्य शतुः वसुरादेशः विकल्पेन खलु, अतः पक्षे तु विदन् यथा पचन् इति साधितः तद्वत् विदन् इति भावः। विदुषी इत्येतस्यापि तर्हि विकल्पः भवितुमर्हति, विन्दति एवं खलु इति विशेषः अस्ति। अतः विद्वन् इति अस्ति तद् इति न भ्रमितव्यं, यतः मम भ्रमः जातः। अस्तु, ततः अग्रिमं सूत्रं पठामः। विशिष्टा व्यवस्था अग्रे उच्यमाना अस्ति। तत्र लक्षणहेतोः क्रियायाः एतत् सूत्रसमनन्तरमेव सूत्रम् अव्यवहितं वर्तते अष्टाध्याय्यां। तदधुना पठ्यमानमस्ति। तौ सत् इति। तौ इति प्रथमाविभक्तेः द्विवचनान्तं भवति। सत् इति तु प्रथमाविभक्तेः एकवचनान्तं भवति। एवं खलु। तत्र व्याख्याता कथयति लटः शतृशानचौ इति सूत्रोपात्तौ शतृशानचौ तच्छब्दः परामर्शति। तौ नाम लटः स्थाने विहितः शतृप्रत्ययः शानच्च शतृशानचौ इत्यर्थः। सम्यक्। तर्हि तदेव सूत्रार्थं पश्यन्तु। तौ शतृशानचौ सत्संज्ञौ स्तः। अनयोः उभयोः का संज्ञा? सत् संज्ञा वर्तते। किमर्था एषा सत्संज्ञा इति चेत् तत्र प्रयोजनमस्ति, तदग्रे वक्ष्यते अधुना। तदर्थम् अग्रिमसूत्रं पठ्यते, तार्तीयीकं तृतीयाध्यायस्थमित्यर्थः। तत्र व्याख्याता इङ्गीतं करोति, नैव समग्रमेव सूत्रं पठति व्याख्याता अपि, मूलेपि अस्ति, पश्यामः। लटः लृटः सद्वा इत्यस्ति। तत्र लृटः सद्वा इत्यत्र लृटः इति प्रथमं पदं षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तं। सत् इति प्रथमान्तं भवति, अपि च वा इति अव्ययपदं भवति। अत्र अनुवृत्त्यादिकं नापेक्षितं। सूत्रे सूत्रार्थः वर्तते। कथयति लृटः शतृशानचौवास्त इत्यर्थः। पूर्वमस्माभिः तत्र लटः स्थाने शतृशानचौ पठितौ। इदानीम् अस्माभिः लृटः स्थाने शतृशानचौ पठ्यमानौ स्तः। तत्र शतृशानचौ इत्यर्थः तौ सत् इति कारणात् लभ्यते। सम्यक्। यतः शतृशानचोः सत् इत्यपि नामकृतं वर्तते। लृटः सत्वा इत्येतदर्थम्, इत्याद्यर्थम्। सम्यक्।
तर्हि सूत्रार्थः स्पष्टः। अग्रे कथयति व्याख्यात व्यवस्थिते इति मूले पश्यामश्चेत् व्यवस्थितविभाषेयं व्याख्यानादिति भावः नित्यमिति मूले पश्यन्तु। तेन अप्रथमासमानाधिकरण्ये प्रत्ययोत्तरपदयोः सम्बोधने लक्षणहेत्वोश्च नित्यं भवति। अयं सत् अथवा एतौ शतृशानचौ इति। एवं खलु विषयत्रयम् अत्र उक्तं खलु न प्रथमाभिन्नसमानाधिकरण्ये अपि च प्रत्ययः परतः अस्ति अथवा उत्तरपदं परतः अस्ति तदापि अपि च सम्बोधने अपि च लक्षणहेतोः च एवं खलु लक्षणहेतोः च नित्यं भवति। अन्यत्र कदाचित् विकल्पः अपि स्यात् परन्तु एषु विषयेषु गम्यमानेषु तु नित्यं भवति इति एषा व्यवस्थितविभाषा शास्त्रकारेण मन्यमाना वर्तते। भाष्यादिषु स्यात् व्याख्याते नित्यमिति। तेन तिङान् निवृत्तिः पक्षे तिङः भवन्ति इति न। यतः देवदत्तः पचति इति इत्यत्र देवदत्तः पचन् नैव चैत्रं पचन्तं चैत्रं पश्य तत्र लटः स्थाने तिपपि भवति नाम पचन् अस्ति यः चैत्रः पचति चैत्रः तं पश्य पचति चैत्रः पश्य। अत्र तथा नास्ति। अत्र तिङां निवृत्तिः भवति नाम नित्यतया अयम् आदेशः भवति इति भावः। परन्तु एषु विषयेषु गम्यमानेषु ते परिगणिताः खलु। किम् अप्रथमासामानाधिकरण्ये प्रत्ययोत्तरपदयोः परतः सम्बोधने परतः लक्षणहेत्वोश्च गम्यमानयोः। सम्यक् कथयति अप्रथमासामानाधिकरण्ये उदाहरति करिष्यन्तमिति मूले पश्यन्तु। करिष्यन्तं करिष्यमाणं पश्य एवं खलु। तत्र कृ धातोः लृट् भवति तस्य स्थाने सदादेशः अर्थात् शत्रुप्रत्ययः शानच प्रत्ययश्च। तत्र स्यदासील्लुटोः इति स्य इति विकरणप्रत्ययः। कृस्य अत् कृस्य आन एवं खलु। वृद्धनोः स्ये इडागमः भवति। धातोः गुणः भवति रपरस्सन् अतः कर इस्य अत् कर इस्य आन करिष्यत् करिष्यान षत्वं भवति करिष्यत् करिष्या करिष्यमाण आनः पक्षे मुगागमोऽपि विशेषः। करिष्यत् करिष्यमाण अणत्वं भवति। करिष्यत् करिष्यमाण इति उभयत्र प्रातिपदिकं सिद्धं भवति। विभक्तिकार्ये कृते द्वितीयविभक्तेः एकवचने तत्र नुं भवति। करिष्यन्तं करिष्यमाणं पश्य। तत्र प्रथमान्ततया अपि भवितुमर्हति करिष्यन् करिष्यमाणः अस्ति इति। तादृशः प्रयोगाः श्रूयन्ते बहवः। व्याख्याता एव व्यवहरति बहुत्र। अस्तु अग्रे तत्र व्याख्याता कथयति प्रत्यये परे उदाहरति। करिष्यतः अपत्यं कारिष्यत इति। अत्र करिष्यतः अपत्यम् इत्येतस्मिन् अर्थे तस्यापत्यम् इत्यनेन सूत्रेण अणप्रत्ययः
एवं खलु। अतः वस्तुतः तत्र अणप्रत्ययस्य विवक्षायां तत्र लृटः स्थाने शत्रुप्रत्ययः आनेयः। शत्रन्तम् आदौ प्रतिपादनीयं, ततः अत्र वस्तुतः प्रत्ययविधानम्, अणप्रत्ययविधानम्। अतः करिष्यत् अण आदिवृद्धिः, कारिष्यत् आ, कारिष्यत विभक्तिकार्ये कृते सति कारिष्यतः इति। आनचः अपि वक्तुं शक्यते, कारिष्यमाणः। सम्यक्। अग्रे गच्छति, उत्तरपदे उदाहरति, करिष्यद्भक्तिरिति कथयति, करिष्यन्ति भक्तिः इति कर्मधारयः। एवं खलु। तर्हि करिष्यन्ति इत्येतस्य पुंवद्भावः भवति। एवं खलु। तत्र पुंवत्कर्मधारयजातीयदेशीयेषु इति खलु उच्यते, तेन स्यात् इति चिन्तयामि। अतः पुंवद्भावे सति स्त्रीप्रत्ययस्य निवृत्तिः भवति। अतः करिष्यद् भक्तिः इति उत्तरपदं किमस्ति, अत्र भक्तिः इत्यस्ति। अतः नित्यतया लृटः सदादेशो भवति इति भावः। सम्यक्। अग्रे गच्छति, सम्बोधने उदाहरति, हे करिष्यन् इति मूले अस्ति खलु। किमपि नास्ति, प्रक्रिया पूर्वदेव अस्ति, सम्बुद्धेः लोपः भवति, तावदेव। अग्रे गच्छति, व्याख्याता कथयति, हे करिष्यन् इति शैष्यमाणा भोक्ष्यन्ते यवनाः इति लक्षणे उदाहरणं। सम्यक्। पूर्वं पठितं खलु, तदत्र लक्षणे उदाहरणमत्र भवति। शैष्यमाणा भोक्ष्यन्ते यवनाः, अयं तु हेतौ उदाहरन् अस्ति इति कथयति व्याख्याता। हेतौ उदाहरति, अर्जयन् अर्जयिष्यन् वसति इति भावः इति उदाहरणं। प्रक्रिया समाना एव, पूर्वमेव पठिता। अत्र स्य इत्यादि विकरणप्रत्ययः भवति, तावदेव। एवं खलु। कथयति, प्रथमासमानाधिकरण्येऽपि क्वचित् यथा पूर्वं तद्वदत्रापि उच्यमानमस्ति। क्वचिदिति अग्रे कथयति, करिष्यति इति करिष्यन्। व्याख्याता कथयति, प्रथमासमानाधिकरण्याभावेऽपि क्वचिदित्यर्थः, कदाचिदित्यपि द्रष्टव्यम्। इदं लृट्शेषे च इति भविष्यदधिकारविहिते लिट्येव प्रवर्तते इति अनवक्लृप्तमर्षयोर् इति भाष्ये स्पष्टम्। अस्तु, सम्यक्। इति एतावान् विशेषः तौ सत् लृटः सद्वा इत्यनयोः सूत्रयोः अत्र पठितः। इदानीम् अग्रिमः कृत् प्रत्ययः पठ्यते। शतृशानचोः विषये पठितमेतावता। अग्रे सूत्रं पठनीयं। मूले व्याख्यायां च सूत्रं दृश्यते, पूञ्यजोः शानन् इति। तत्र पूञ्यजोः इति षष्ठीविभक्तेः द्विवचनान्तं भवति। व्याख्याता कथयति, पञ्चम्यर्थे षष्ठी, एषा पञ्चम्यर्थे षष्ठी भवति इति व्यत्ययेन। एवं खलु। कथयति, आम्, तर्हि पूङ् च यज् च, पूञ्यजौ तयोः, पूञ्यजोः। शानन् इति तु प्रथमान्तं। कथयति, शेषपूर्णमिदं किं वर्तमाने इति मूले पश्यन्तु। वर्तमाने नाम वर्तमाने पूङ् धातोः यजधातोः च शानन् भवति। वर्तमाने लट इत्यतस्तदनुवृत्तेरिति भावः। लड्ग्रहणं तु निवृत्तम्। लटः स्थाने इदं भवति इति नास्ति।
वर्तमानकालवृत्तिः यः पूङ् धातुः यः व्यजधातुः ततः साक्षात् शानन् भवति इति भावः। कथयति ततश्च नाम लड्ग्रहणं तु निवृत्तं ततश्च मूलादिवत् स्वतन्त्रोऽयं न तु शत्रादिवल्लादेशः लादेशः नास्ति तथा च कर्तर्येवायं न तु भावकर्मणोः। सम्यक् न च लादेशत्वाभावे सोमं पवमान इत्यत्र कर्मणि षष्ठी स्यात् इति वाच्यं न लोकाव्यनिष्ठाखरतॄणाम् इति सूत्रे तनिति प्रत्याहार इत्युक्तत्वात् तत्र अयमपि अन्तर्भवति इति भावः। एवं खलु। अस्तु उदाहरणं पवमानः यजमानः तत्र पूङ् धातु पू इति भवति ततः शानन् शाननः आन इति अवशिष्यते। शानचि शाननि तु अनुबन्धभेदः भवति। अनुबन्धभेदकारणात् स्वरभेदोऽपि भवति। अत्र नित्स्वरः तत्र चित्स्वरः। तर्हि पू आन शप् धातोः गुणः अवादेशः पव आन आनेमुक् पवमान एवं खलु इति सिद्ध्यति। धातोः गुणस्तु सार्वधातुकार्धधातुकयोः। एवमेव यजमानः यजधातोः शानन् अतः यजमानः पवमानः यजमानः इति उदाहरणद्वयमत्र सिद्ध्यति। कर्तृर्थे एव इदं तत्र पुङ् पवने इति धातुः भवति। पवमानः इत्यत्र यज् इति तु देवपूजासङ्गतिकरणदानेषु इत्यादिषु अर्थेषु भवति। सम्यक्। अग्रे अग्रिमं सूत्रम् अधुना पठनीयं। व्याख्याता इङ्गितं करोति ताच्छील्य मूले सूत्रं पश्यामश्चेत् ताच्छील्यवयोवचनशक्तिषु चानश् इत्यस्ति। तत्र ताच्छील्यवयोवचनशक्तिषु इति सप्तम्यन्तं भवति। सप्तमी विभक्तेः बहुवचनान्तं भवति। चानश् इति प्रथमान्तं। तत्र ताच्छील्यञ्च वयोवचनञ्च शक्तिश्च ताच्छील्यवयोवचनशक्तयः तासु ताच्छील्यवयोवचनशक्तिषु एवं खलु। इतरेतरयोगद्वन्द्वः प्रकृते भवति। सप्तम्यन्तमिदं पदं चानश् इति तु प्रथमान्तं भवति। तर्हि शानच् पूर्वं पठिता तदनन्तरं शानन् पठिता अधुना चानश् पठ्यमानः वर्तते। अत्रापि आन इत्येव अवशिष्यते नाम अनुबन्धविनिर्मुक्तस्य चानशः आन इत्येव अवशिष्यते। तदेव कथनस्ति चानशि चशावितौ मूले उच्यते किम् एषु द्योत्येषु कर्तरि शानच् कर्तरि कृत् इति कृत्वा अयमर्थः कर्तरि शानच् इति प्रत्ययो भवति। सम्यक्। तत्र ताच्छील्य उदाहरति भोगं भुञ्जान इति भोगशीलः इत्यर्थः। नाम भोगः भोक्तव्यः इति एतादृशस्वभावयुक्तः यः सः। सम्यक्। तर्हि प्रकृते भुजपालनाभ्यवहारयोः इति धातुः भवति। शानच् प्रत्ययः श्नं विकरणः अयम् अतः श्नमपि भवति। भू न ज आन श्नसोरल्लोपः नकारोत्तरवर्तिनः अकारस्य लोपः भुन् ज आन ततः नश्चावदान्तस्य झलि अनुसारस्य इवर्सवर्ण भुञ्ज आन भुञ्जान विभक्तिकार्ये कृते भुञ्जानः भुञ्जानो भुञ्जानाः इत्यादयः
प्रयोगाः अत्र भवन्ति। तत्र वयोवचने शक्त्याञ्च उदाहरणम् अग्रिमपाठे पठिष्यामः। अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हृदिवन्तो ष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अयम् 31 पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।